नमो नमः अस्मच्छिक्षकेण स्वरूपनाम्ना बहु समीचीनतया दिगन्तसिद्धिविषये लिखितं व्याख्यानं वर्तते ततः अहं सारांशं प्रस्तोतुमिच्छामि प्रथमं धातुगणानां परिचयः अत्र किमपि तिङन्तं रूपं पश्यतु तिङन्तं नाम पठति लिखति गच्छति इत्यादिकं रूपं तत्र पठ् इति धातुः सर्वैः ज्ञातं ति इति तिप् इति प्रत्ययः अपि ज्ञातं स्यात् पट् ज्ञातं ति ज्ञातं मध्ये अ इति किमर्थं योजितं वर्तते किमर्थं पठति इति नास्ति इति भवद्भिः प्रष्टव्यं तर्हि उत्तरम् एवं भवति पट् इति धातुः भ्वादिगणे भवति भ्वादिगणे भवति ततः शप् प्रत्ययः आदिष्टो भवति प्रत्यय आदिष्ठो भवति अतः एव तत्र अ इति दृश्यते अ इति विकरणप्रत्ययः पट् इति धातुः अर्थं निर्दिशति अ इति विकरणप्रत्ययः ति इति आख्यातप्रत्ययः तिङ्प्रत्ययः इत्यपि उच्यते एवं के ते गणाः इति पश्यामः भ्वादिगणः इति प्रथमगणः भू इत्यादयः धातवः भवति इतिवत् रूपाः भवन्ति तत्र अन्ते विकरणप्रत्ययः अ इति भवति शप् इति विकरणप्रत्ययः अनुबन्धलोपानन्तरम् अ इति अवशिष्टः भवति यथा खाद् खादति पठ् पठति क्रीड् क्रीडति वद् वदति अदादिगणे विकरणप्रत्ययो नास्ति शपः लुक् भवति लुक् नाम अदर्शनं एवं तर्हि धातोः साक्षात् तिङ्प्रत्यययोजनं भवति यथा अस् धातोः अस्ति इति रूपं हन् धातोः अहन्ति इति रूपं वच् धातोः वक्ति इति रूपम् इत्यादि ढोत्यादिगणे तावत् विकरणप्रत्ययः अपि तत्रापि नास्ति अत्र शप् प्रत्ययः श्लु इति आदेशो भवति नाम तत्रापि किमपि अन्ते योजनम् इति न भवति तथापि धातोः द्वित्वम् इति कार्यं भवति द्वित्वं नाम किं द्वित्वं नाम अत्र पश्यतु दा इति धातोः ददाति इति रूपं धा इति धातोः धातोः दधाति इति रूपं भि इति धातोः बिभेति इति रूपम् एवमेव दिवादिः इति अग्रिमः चतुर्थः गणः दिवादिगणे धातोः ष्यन् इति विकरणप्रत्ययो भवति ष्यन् इति विकरणप्रत्ययः तत्र अन्ते य इति योजनं भवति यथा नश् इति धातुः नश्यति नृत् इति धातुः नृत्यति कुप् इति धातुः कुप्यति क्रुद्ध इति धातुः क्रुध्यति इत्यादि स्वादिगणे तावत् श्नु इति विकरणप्रत्ययः अन्ते अनुबन्धलोपानन्तरं नु इति स्थाति तत्र पुनः अग्रे पित्वान् प्रत्ययो भवति चेत् तत्रापि गुणः भवति तस्मात् नो इति भवति अतः एव आप् इति धातोः आप्नोति इति रूपं प्राप्नुमः छि इति धातोः छिनोति इति रूपं शक् इति धातोः शक्नोति इति रूपं धू इति धातोः धुनोति इति रूपम् एवम् अग्रिमः गणः तुदादि इति अत्र विकरणप्रत्ययः शप् श अस्ति यथा आदिमे गणे द्वादिगणे शप् इति विकरणप्रत्ययो आसीत् प्रत्यय आसीत् एवं तथा अत्रापि विकरणप्रत्ययः श इति अन्ते अ इति अवशिष्यते एवं मिल् धातो मिलति लिख् धातो लिखति इत्यादिकं रुधादिगणं पश्यामः अत्र विकरणप्रत्ययः श्नम् इति श्नम् इति अत्र न इति अवशिष्यते अन्ते न योजनं भवति छिद् छिनत्ति
तृद् तृणत्ति भिद् भिनत्ति इत्यादिकं रूपं वयं पश्यामः। तत्र किमर्थं भिद्नाति छिद्नाति छिद्नति भिद्नति इति नास्ति इति पश्चात् द्रक्ष्यामः। इदानीं केवलं परिचयमात्रं। धनादिगणः अष्टमो गणः, अत्र विकरणप्रत्ययः अस्ति उ इति। तत्रापि पित्वान् तिङं तप् पित्वान् तिङ् अग्रे आगच्छति चेत् तस्यापि गुणः भवति ओ इति पश्यामः वयम्। एवं कृ इति धातोः करोति, तृण् इति धातोः तृणोति, सन् इति धातोः सनोति इत्येवं रूपं पश्यामः। क्रियादिगणः गणः नवमगणः, अत्र धातोः विकरणप्रत्ययः श्ना इति भवति। श्ना इति विकरणप्रत्यये अनुबन्धलोपानन्तरं ना इत्यवशिष्यते, तत्र धातोः ना इति योजनं भवति। यथा गृह् धातोः गृह्णाति, ज्ञा धातोः जानाति, अश् धातोः अश्नाति इत्यादि रूपाणि वयं पश्यामः। अत्र स्तब् स्तब्नाति एवम्। अन्तिमो गणः चुरादिगणः, दशमः गणः। अत्र स्वार्थे णिच् प्रत्ययो भवति, अतः तदनन्तरं शप् पुनः आगच्छति। एवम् अय आहत्य अय इति अन्ते योजनं भवति। यथा क्षल् इति धातोः क्षालयति इति रूपं, प्रेष् इति धातोः प्रेषयति इति रूपं, कथ् इति धातोः कथयति इति रूपम्। एवं जातः भवतां धातुगुणानां परिचयः। अत्र किमर्थं तावत् कुत्रचित् धातोः परिणामः दृश्यते, परिवर्तनं दृश्यते। यथा क्षल् धातोः क्षाल् इति अभवत् खलु, अत्र क्ष इति अस्ति, क्षाल् क्षालयति इति अस्ति, किमर्थं क्षलयति इति नास्ति, तत्सर्वं पश्चात् पश्यामः। एवमेव भूधातोः भवति इति किमर्थं नास्ति, भवति इति किमर्थमस्ति इत्येतत् सर्वम् अग्रे पश्यामः।